सुस्वागतं च सर्वेभ्यः। अद्य वेदान्तस्य मूलतत्त्वानि इति विषयमधिकृत्य इयं संगोष्ठी प्रवर्तते। संगोष्ठ्याः निर्विघ्नसमाप्त्यर्थं मङ्गलाचरणं करिष्यन्ति बेलुडमठस्थित रामकृष्ण मठ विवेकानंद वेद विद्यालयस्य छात्राः ते समाहूयन्ते। हरिः ओम्। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। सुखं मे खाय मेक्षै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् विद्योमुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामृतः। एतत्ते रुद्रा वसन्तेन परो मूजवतोतिः अवतत धन्वा पिनाकावसः कृतिवासा अहिगुं सन्नः शिवोतिः त्र्यायुखं च मदग्नेः कश्यपस्य त्र्यायुखं तद्देवे कुत्र्यायुखं तन्नो अस्तु त्र्यायुखं शिवो नामाशिष्वदितिस्ते पिता नमस्ते अस्तु मामाहि पुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय राय स्पोखाय सुप्रजास्वाय सुवीर्याय हरिः ओम्। ॐ शान्ति शान्ति शान्तिः। हरिः ओम् तत्सत्। श्रीरामकृष्णार्पणमस्तु। साधुवादैर्विभूष्यन्ते अमीपटवः क्षोणीभृद्वरसानुवर्ति वटवृक्षाधः प्रदेशस्थिता मुद्रा पुस्तक बौनयुग शमयुता नासाग्रदृष्टिः सदा पाराशर्यसुतादिकान् मुनिवरान् संबोधयन्ती परं मुद्रा काचन मुक्तिदान निपुणा निद्राति जागर्ति वा।
नमः श्री दक्षिणामूर्तये। सम्प्रति अस्य रामकृष्ण मिशन इंस्टिट्यूट ऑफ कल्चर इत्याख्यस्य संस्थानस्य भारततत्त्व विद्या संकायस्य प्रमुखाः स्वामिनः यादवेन्द्रानंद महाराज पादाः अस्याः संगोष्ठ्याः विषयं निरूपयिष्यन्ति। ते प्रार्थ्यन्ते कृपया आगच्छन्तु। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोः श्रुत्वा प्रणमामि मुहुर्मुहुः। श्री रामकृष्ण शारदादेव्योः चरणेषु सहस्रं प्रणामान् निवेद्य अद्यतनस्य कार्यक्रमस्य आरम्भः क्रियते। संस्कृत अध्ययनस्य संवर्धनार्थं वेदान्तस्य मूलतत्त्वानि इति विषये एकदिवसात्मके अस्मिन् परिसंवादे सर्वेभ्यः स्वागतं व्याह्रियते। वेदान्त सर्वेषां रुचिविषयः। इदं महद्दर्शनं यत् जनेभ्यः मोक्षस्य मार्गं दर्शयति। विवेकानन्दस्वामिभिः अयं वेदान्तः गृहीतः। तम् अवलम्ब्य च स्वस्य वाणी प्रदत्ता। श्रीरामकृष्णः वेदान्तस्य कानिचन मूलतत्त्वानि अत्यन्तं सरलतया प्रतिपादितवान्। अपि च वेदान्तस्य त्रयाणां दर्शनानां सुष्ठु समन्वयं कृतवान्। बहुभिः आचार्यैः वेदान्ते भाष्यादिकं रचितमस्ति। प्राचीनानां ऋषीणाम् अतीन्द्रियदर्शनात् इदं तत्त्वज्ञानं सहस्रशः जनैः सहस्रशः संवत्सराणि अनुसृतम्। इदं सर्वं देववाण्या संस्कृतभाषाया प्रवृत्तम्। संस्कृतस्य संवर्धनार्थं रामकृष्ण मिशन संस्कृतिकेन्द्रम् अस्मिन् परिसंवादे सर्वेभ्यः संस्कृतानुरागिभ्यः वेदान्तजिज्ञासुभ्यश्च सर्वेभ्यः स्वागतं विज्ञापयति। अद्यतनस्य परिसंवादस्य वक्तारः सत्रेषु विभक्ताः सन्ति। प्रत्येकं वक्तारः निर्दिष्टे 25 निमेषात्मके काले सम्भाषणं प्रस्तौति। सत्रान्ते 5 निमेषाः प्रश्नोत्तराय निर्दिष्टाः सन्ति। तत्र विदुषां दलं वक्तृभ्यः प्रश्नान् करिष्यति। वाक्येन वाक्याभ्यां वा उत्तरं दातुं शक्यं, तथा लघु प्रश्नः कर्तव्यः। दीर्घप्रश्नाः दीर्घोत्तराणि च न कर्तव्यानि। सर्वेभ्यः वक्तृभ्यः सविनयं निवेदनं यत् स्वभाषणं निर्दिष्टे काले एव समापनीयम्। अद्यतनस्य परिसंवादस्य वक्तारः सर्वेपि महापण्डिताः सन्ति, परन्तु अत्र तत्त्वस्य आचारस्य च समन्वयः काम्यते। अप्रियस्य कार्यस्य करणाय मां न प्रेरयन्तु। वयं निर्दिष्टे काले आरम्भं कुर्मः, निर्दिष्टे काले च समाप्तिं कुर्मः। मन्ये मद्वचनं सर्वेषां कृते स्पष्टम् अस्ति। भगवतः आशीर्वादः अस्मिन् कार्यक्रमे अस्मासु च सर्वेषु भवतु इति प्रार्थये। धन्यवादः।
परम्परामनुसृत्य मंगलाचरणात् परम् अस्माकं शास्त्रेषु अनुबन्धानां विचारः क्रियते। अद्यतनसंगोष्ठी प्रारब्धा वर्तते। अतः अहं रवीन्द्रभारती विश्वविद्यालयस्य अध्यापकान् आचार्यान् भास्करनाथ भट्टाचार्य चरणान् अनुरुन्धे ते कृपया मंचं समाविश्य वेदान्ते अनुबन्धाः इति विषये स्ववक्तव्यं प्रस्तुवन्तु। अस्याः संगोष्ठ्याः इदं प्रथमं सत्रम्। अस्मिन् सत्रे प्रथमवक्तारः भवन्ति आचार्याः भास्करनाथ भट्टाचार्य महोदयाः, तथैव अपरा वक्त्री वर्तते प्रोफेसर रत्ना वसु महोदया। तामपि अहम् अनुरुन्धे कृपया मंचम् आगच्छन्तु। अत्र प्रश्नानाम् उच्चारणाय अहं विवेकानंद विश्वविद्यालयस्य संस्कृतविभागस्य अध्यक्षान् जपसिद्धानंद स्वामिनः तथैव तत्रैव वेदान्ताध्यापकं नागराज भट्ट महोदयं, नीरज भार्गव महोदयं च सम्प्रार्थये ते अपि तत्र आसनं समलङ्कुर्वन्तु इति। सम्प्रति वेदान्ते अनुबन्धाः इति विषयः प्रस्तूयते भास्करनाथ भट्टाचार्य महोदयैः। ओम तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नोऽस्तु द्विपदे शञ्चतुष्पदे। ओम शान्तिः शान्तिः शान्तिः। मान्याः, बहुश्रुतं बहुचर्चितं बहु आलोचितं तथापि दुरूहं भवति यादृशं तत्त्वं तादृशं वेदान्ततत्त्वं भवति। तत्र अनुबन्धाः शास्त्रादौ सर्वैरेव शास्त्रविद्भिः आलोचिताः वर्तन्ते। नायं वेदान्तवित् नायं शास्त्रवित्, तथापि दैवानुग्रहेण स्वामिपादानाम् अनुग्रहेण मूर्खोपि कदापि पंडितायते। तदर्थम् इदमाचरणमस्य मूर्खस्य। यदा श्रूयते इदं प्रथमतया वक्तुमिष्यते नेयं वाणी पंडितानां कृते, नेदमालोचनं पंडितानां कृते, अपि तु ये खलु विद्यार्थिनः भवन्ति, अस्माकं परम्परायाः धारकाः वाहकाः भविष्यन्ति, तेषां कृते
किंचिदालोचनं सम्मुखे दीयते। यतोहि यदि किमपि मिष्टचूर्णं सुमिष्टद्रव्यचूर्णं भूमौ दीयते, पिपीलिकाः आगच्छन्ति। प्रथमतया एका पिपीलिका आगच्छति, तदनन्तरं तां पिपीलिकाम् अनुसृत्य पिपीलिकाः आगच्छन्ति। तदर्थं मदीयाः केचन प्रश्नाः अत्र कथनद्वारेण उपस्थाप्यन्ते। यतोहि पिपीलिकाः गजाः भविष्यन्ति, दिग्गजाः भविष्यन्ति इत्याशा स्महे वयम्। यथा आलोचनं श्रूयते, सर्वेषामेव शास्त्राणां ग्रन्थारम्भे केचन विषयाः सुनिर्दिष्टतया आलोचिताः भविष्यन्ति। तेषु अनुबन्धः कश्चन विषयः। यस्मिन् अनुबन्धे सर्वस्य शास्त्रस्य सम्पूर्णस्य ग्रन्थस्य उद्देश्यं किम्, किमर्थमयं ग्रन्थः प्रवृत्तः, तस्यां परम्परायां तादृशः विषयः तत्र आलोचितः भवति। अपि च तस्मिन् विषये यत्र यत्र अनुबन्धाः आलोचिताः भवन्ति, तस्मिन् विषये के कः वा अधिकारिणः अधिकारी वा भवति। तदनन्तरम् अधिकारिणा सह तस्य ग्रन्थस्य अर्थात् ग्रन्थात्मकस्य विषयस्य सम्बन्धः कीदृशः, अपि च किमर्थं तस्य ग्रन्थस्य अध्ययनम् अस्माभिः करिष्यते। अद्य अस्माकम् अत्र उदाहरणरूपेण इदं सत्रं यदि उदाह्रियते चेत्, सत्रेणानेन प्रयोजनं किं भविष्यति अस्य सत्रस्य? सत्रं यदि न स्यात् का नो हानिः, सत्रं यदि स्यात् कोऽस्माकं लाभः? अत्र सत्रे के भागग्रहीतारः, वक्तारः, श्रोतारो वा के भविष्यन्ति? तर्हि ग्रन्थतया अस्य सत्रस्य यदि ग्रहणं क्रियेत अस्माभिः, तर्हि सत्रम् अथवा वेदान्तसत्रम् अथवा वेदान्तदिवसः, वेदान्तदिवसं वा यदि अस्माकम् अद्य ग्रन्थस्य नाम वेदान्तदिवसः स्यात्, तर्हि अस्य वेदान्तदिवसात्मकस्य ग्रन्थस्य अधिकारिणः के? तत्र अधिकारिद्वयमस्ति। वाचकरूपेण केचन अधिकारिणः भवन्ति, श्रोतृरूपेण केचन अधिकारिणः भवन्ति। आहत्य सर्वे इदानीन्तनकाले अस्यां कक्षायाम्, अस्मिन् वर्गे वा सत्रे वा तैव अधिकारिणः भवन्ति, ये खलु निर्वाचिताः। अस्मत्प्रकल्पद्वारेण ये खलु निर्वाचिताः भवन्ति, तैव अधिकारिणः। तैः सह सत्रस्यास्य सम्बन्धः कः? सत्रेऽस्मिन् ये विषयाः समालोचिताः भविष्यन्ति, तैः विषयैः वेदान्तस्य, वेदान्तदर्शनस्य, वेदान्तपरम्परायाः ये विषयाः समुद्घाटिताः भविष्यन्ति, ते तु ज्ञानविषयात्मकाः। तैः ज्ञानविषयात्मकैः विषयैः ये खलु ग्रहीतारः भवन्ति, तैः सह बोध्यबोधकभावलक्षणः सम्बन्धः। बोद्धारः, श्रोतारः यदि बोद्धारः स्युः, तर्हि तैः बोधिभिः सह वक्तृभिः अथवा विषयस्य अयं सम्बन्धः। प्रतिपादकः प्रतिपाद्यभावसम्बन्धः, प्रतिपाद्यप्रतिपादकभावसम्बन्धः। प्रतिपादकः कश्चन वर्तते,
यदि ग्रंथो वा भवति, यदि स्यात् यः कथयति स एव ग्रन्थः, तेन सह श्रोतृभिः सम्बन्धः, प्रतिपादकः, प्रतिपाद्य विषयः, वयं सर्वे प्रतिपादकाः भविष्यामः। केवलं मंचस्य केचन अधिमंचं विराजन्ते, इदं समग्रं यदि मंचं स्यात् तो वयं सर्वे अधिमंचं स्मः। तर्हि अस्माकम् इदमेव कर्तव्यमस्ति यत् तेषां विषयाणां यथा काम्यते अध्यक्षेण न तु उत्प्रश्नेन सन्तरणं द्विविधं भवति। श्रोतस्य प्रतिकूलं सन्तरणं भवति, श्रोतस्य अनुकूलमपि सन्तरणं भवति। श्रोतस्य प्रतिकूलं यदि अस्माभिः सन्तरणं सन्तरिष्यते तर्हि हस्तेषु व्यथा आगच्छति, परन्तु अग्रे सरणं बाध्यते। परन्तु श्रोतस्य अनुकूलं यदि सन्तरणं क्रियते तर्हि द्रुतम् अस्माकं समम्बोनं यद्भवति, लक्ष्यं यद्भवति, तल्लक्ष्यं प्रति अस्माभिः गन्तुं शक्यते। तदर्थम् इमे कथयन्ति, नैयायिकाः वा भवन्तु, वैदान्तिकाः वा भवन्तु, मीमांसकाः वा भवन्तु, सर्वे तेषां स्वमार्गेण स्व उपायद्वारेण अनुबन्धस्य अर्थात विषयचतुष्टयस्य, अनुबन्धे विषयचतुष्टयाः प्रायशः आगच्छन्ति। तेषां विषयाणां सन्निवेशः शास्त्रादौ क्रियते। तेषाम् अनुबन्धानाम् उपक्रमः तत्र क्रियते। तदर्थं स्मर्यते सर्वेषामेव शास्त्राणां, भट्टचरणानां काचन वाणी, कुमारिलभट्टपादानां सर्वेषामेव शास्त्राणां सम्बन्धो वापि कस्यचित् यावत् प्रयोजनं नोक्तं तावत् तत्केन लिख्यते। ज्ञातार्थं ज्ञातसम्बन्धं श्रोतुं श्रोता प्रवर्तते, शास्त्रादौ तेन वक्तव्यः सम्बन्धः स प्रयोजनः। यदि वेदान्तस्य सत्रमिदं वेदान्तस्य स्यात्, अवश्यमेव वेदान्तस्य, किमर्थं वेदान्तस्य, इमे वारं वारं मया उच्यन्ते। इमे स्वामिपादाः ये भवन्ति ते तु अतीव विद्वांसः नाहं कथयिष्यामि, चतुराः कथयिष्यामि। किमर्थं? तेषां ग्रहणं किं? वेदान्तशब्दे वेदशब्दस्य ग्रहणमस्ति, अन्तशब्दस्य ग्रहणमस्ति। तर्हि आदिरन्तेन सहेता इति न्यायात् वेदस्य, न तु वेदस्य, न केवलं वेदान्तस्य, अपि तु वेद वेदांग वेदांत विद्यास्थानानां ग्रहणं तैः एकस्मिन्नेव शब्दे कृतं। तर्हि तेषां सर्वेषाम् अस्माकं विद्याप्रस्थानानां ये खलु अधिकारिणः भवन्ति, ये खलु विषयाः भवन्ति, यावन्ति प्रयोजनानि भवन्ति, ये च सम्बन्धाः भवन्ति, तेषां सर्वेषां यथा एकेनैव शब्देन वेदान्तग्रहणेन सर्वेषामेव शास्त्राणां के अधिकारिणः भविष्यन्ति, के वा विषयाः भविष्यन्ति, यथा आगच्छेत् तथा एभिः दृढीकृतं। धन्याः वयं तदर्थम्। इयमेव दृष्टिर्भवति। ये वैयाकरणानां दृष्टिः काचन वर्तते, ते इत्थमाचरन्ति, अर्धमात्रा लाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः। यावत् संक्षेपतया वेदान्त एकेनैव शब्देन सर्वशास्त्रप्रस्थानानाम् उपस्थापनं तैः अत्र विहितं। कृतार्थाः वयं। तर्हि वेदान्तस्य अधिकारिणः सर्वे ज्ञायन्ते, परन्तु नायं वेदान्ताधिकारी। तदहं न केवलं विनयात् कथयामि, सत्यं वच्मि। नायम् अधिकारी शास्त्रेषु।
अहेतुकी कृपया एतत् सञ्जातम्। तत्र अधिकारी विषय संबंध प्रयोजन ईदृशः क्रमः कुत्रापि दृश्यते। कुत्रापि वा दृश्यते विषयः विषयाधिकारी प्रयोजन संबंधः, कुत्रापि वा संबंध विषयाधिकारी प्रयोजन। तर्हि प्रश्नः कश्चन निर्दिष्टः क्रमः तत्र वर्तते न वा? क्रमः किम् अभीप्सितः ज्ञानलाभे अनुबन्धान ईप्सितो न वा? यथा तथा वा भवतु, तत्र अधिकारी विषये वेदांत दर्शनस्य यत् स्मर्यते मया बाल्ये कश्चन प्रकरणग्रन्थः जनकेन आदिष्टः। सर्वैः ज्ञायते, तत्तु पठ्यते पाठ्यते च। वेदान्तसारः, सदानंद योगीन्द्रकृतः वेदान्तसारः। तत्र अखण्डं सच्चिदानन्दम् अनेन क्रमेण ग्रन्थस्य आरम्भो भवति। तदनन्तरं क्रमशः ग्रन्थारम्भे तत्र योगीन्द्रेण अनुबन्धचतुष्टयानाम् उपस्थापनं कृतम्। प्रथमतस्तु अधिकारी विषय संबंध प्रयोजनानि। अनुबन्धो नाम तत्र अधिकारी विषय संबंध प्रयोजनानि। तदनन्तरं गत्वा स कथयति अधिकारी तु अतीव दीर्घमेकं वाक्यं तत्र वर्तते। अधिकारी तु विधिवदधीत वेद वेदांगत्वेन आपाततोऽधिगताखिल वेदार्थोऽस्मिन् जन्मनि जन्मान्तरे वा काम्य निषिद्ध वर्जन पुरस्सरं नित्य नैमित्तिक प्रायश्चित्तोपासनानुष्ठानेन निर्गत निखिल कल्मषतया नितान्त निर्मल स्वान्त साधन चतुष्टय संपन्न प्रमाता अधिकारी भवति। यावत् यदा वा प्रमाता शब्दः श्रूयते तत् प्रमाता शब्दश्रवणेनैव मनसि पुनः कश्चन प्रश्नः आगच्छति। स च अयं प्रश्नः अस्माकं वेदान्त ग्रन्थेषु पठनकाले प्रकारचतुष्टयम् आगच्छति। प्रकारचतुष्टयं प्रमाता प्रमेयं प्रमाणं च। किमिदं प्रकारचतुष्टयम् अधिकारी विषय संबंध प्रयोजन भेदेन आगच्छति। प्रकारचतुष्टयं यदि चतुष्पार्श्वेषु तिष्ठति, यदा अस्माभिः अभ्यर्चनम् अर्चनं क्रियते, देव्याः अंगदेवतायाः अर्चनं क्रियते, ते अंगदेवताः चतुष्पार्श्वे दक्षिणपार्श्वे वामपार्श्वे पुनः उपरि वामपार्श्वे पुनः दक्षिणपार्श्वे तिष्ठति। मध्ये श्रेष्ठ देवतां संस्थाप्य अस्माभिः अंगदेवतानां पूजा क्रियते। ये खलु शाक्ताः, तस्य शाक्तम् अस्ति मध्ये, अन्यत् सर्वं पार्श्वेषु। तर्हि प्रकारचतुष्टयं मध्ये विराजते स्वयं वेदान्तग्रन्थः, यस्य ग्रन्थस्य अध्ययनम् अस्माभिः क्रियते। तर्हि अनुबन्धानाम् अधिकारी, तर्हि प्रमाता शब्दस्य उल्लेखः तत्र योगीन्द्रेण कृतः। तर्हि प्रमाता प्रथमः प्रकारः। ज्ञानं यद् भवति तस्य ग्रन्थस्य अध्ययनेन प्रमेय वस्तु यस्य वस्तुनः ज्ञानं भवति। तर्हि ज्ञानं वस्तु तत् किं पृथक् अथवा एकमेव? अपि च प्रमाणं येन खलु येन मार्गेण ज्ञानं भवति तत्तु प्रमाणं। तर्हि अधिकारी प्रमाता, विषय प्रमेय संबंध न भविष्यति तत्र प्रकारचतुष्टयेषु तस्य अवस्थापनं। तर्हि अधिकारी विषयः, अत्र वेदान्तस्य ग्रन्थस्य विषयः
वेदान्तदर्शनानां वादरायणसूत्राणाम् इव ब्रह्मणोरैक्यं तादृशं सम्बन्धः यः पठति वयं विद्यार्थिनः पठामः तेन सह बोध्यबोधकभावलक्षणः अथवा प्रतिपाद्यप्रतिपादकभावलक्षणः सम्बन्धः कदापि कदापि तस्ततो गच्छति येन सह यस्य सम्पर्को भवति तदा तस्य सम्बन्धोऽपि तिष्ठो अवश्यमेव तिष्ठो भवति। अपि च प्रयोजनम् अनुद्दिश्य अस्माभिः न किमपि क्रियते। कथं करिष्यते? को लाभः अस्माकं वेदान्तदर्शनस्य अध्ययने? कः लाभः? तत् केन ज्ञास्यते? कः ज्ञापयिष्यति? वेदान्तदर्शनस्य अध्ययनेन अस्माकं कः लाभः? येन कदापि रसगोलकं न भुक्तं तस्य ईदृशः प्रश्नः समीचीनः। रसगोलकभक्षणेन किं भवति? कः लाभः? रसगोलकम् इदानीं स्वीकुरु, स्वीक्रियतां रसगोलकं। रसगोलकस्वीकरणादनन्तरम् अस्माभिः पुनर्न वक्तव्यं रसगोलकस्वीकारे का युक्तिः अस्माकं। तत्र प्रश्नः आगच्छति। वेदान्तदर्शनं रसगोलकम् एकमेव वस्तु, उपमानोपमेयभावस्तत्र स्थाप्यते नहीं। किमपि केवलं मिष्टं वस्तु अत्र स्थापयामि तदर्थं यं मिष्टमन्तरेण समग्रं जीवनं यथा व्यर्थं स्यात्, सुगर यदि न स्यात् अस्माकं शोणिते अस्माकं जीवनं व्यर्थं, तद्वत् वेदान्तदर्शनं यदि न स्यात् अस्माकं जीवने जीवनमिदं व्यर्थं। समग्राणां शास्त्राणां परिणमनं वेदान्ते भवति, आग्रहः वेदान्ते भवति, आरम्भः वेदान्ते भवति। तदर्थं वेदान्तशास्त्रस्य यादृशं सत्रमत्र आयोजितं तत् समीचीनतया इदानीन्तने काले ऐहिके वा अमुद्रिके वा अस्य प्रयोजनं तदा भविष्यति, अस्माकम् अनुभवे आगमिष्यति यदा अस्य ग्रहणम् अथवा ग्रहणस्य यत्नः प्रयत्नः करिष्यते। एभिः पटुभिः बालकैः विद्यार्थिभिश्च अस्माभिश्च यादृशः प्रयत्नस्य समारम्भः कृतः। तदर्थं धन्यवादार्हाः भवन्ति। मम समयः 4:35 अस्तु, तदर्थं धन्यवादाः, नमस्काराः। विद्वद्भ्यः प्रश्नाः सन्ति चेत् पृच्छ्यन्ताम्। आचार्य, संबंधः कयोर्मध्ये अपेक्षितः अस्ति? अधिकारिणा सह विषयस्य, अधिकारिणा सह विषयस्य सम्बन्धः कः सम्बन्धः भवितुमर्हति? अधिकारिणा सह विषयस्य यः खलु पठति, न तथा सम्बन्धः किञ्चित् यः खलु पठति तेन सह यः ग्रन्थः यं ग्रन्थं वा पठति तस्य ग्रन्थस्य प्रतिपाद्यविषयः तेन सह बोध्यबोधकभावलक्षणः। अयं बोधकः अधिकारी बोधकः अस्ति। अधिकारी अवगच्छति, स अवगच्छति। बोधकः शास्त्रं भवति। न आचार्य
आचार्य एवं भवितुं नार्हति। हाँ। अधिकारिणा साकं विषयस्य बोध्यबोधकभावः नहीं तत्तु मया उक्तं स्थानात् स्थानान्तरं यथा गच्छति अर्थात् अस्माभिः अद्यावधि यत् पठितं तदनुसारम् अधिकारिणा सह विषयस्य सम्बन्धः इति मया न श्रुतः। नहीं अधिकारिणा सह विषयस्य न सम्बन्धः। अधिकारी तु पठति तर्हि केन साकं सम्बन्धः तत् उच्यते। तत्तु अधिकारी विषय संबंध प्रयोजन तर्हि अधिकारी विषय अधिकारी गच्छति शास्त्रेषु न केन साकं सम्बन्धः विषयेन सह कस्य विषयेन यादृशः विषयः पठ्यते तेन सह यः खलु पाठयति यादृशं विषयं पाठयति। एवं नास्ति आचार्य। अधिकारिणा साकं अथवा पाठकेन साकं विषयस्य सम्बन्धः तत्र विषयस्य सम्बन्धो न। तर्हि केन साकं भवतां सम्बन्धः इष्टः एवं तु वयं भ्रान्ताः। अस्य क्रियते। प्रतिपादकः वेदांत दर्शनम प्रतिपाद्य ब्रह्म वस्तु ब्रह्म प्रतिपाद्य विषयेन सह अस्य ग्रंथस्य संबंधः अस्य ग्रंथस्य विषयः जीवब्रह्मणोरैक्यं तर्हि तेन सह अस्य संबंधः प्रतिपाद्य प्रतिपादकः अयं ग्रंथः प्रतिपादकः जीवब्रह्मणोरैक्यं तेन सह अस्य संबंधः प्रतिपाद्य प्रतिपादकः सम्यक्। इदानीं जिज्ञासया अयं प्रश्नः नित्यकर्मणां स्थानं किम् अद्वैत वेदान्तशास्त्रानुसारम् इति। नित्यकर्मणां स्थानं यथा मीमांसकाः नित्यकर्मणाम् अनुष्ठानेन न किञ्चित् विशिष्टं फलम् उत्पद्यते अदृष्टप्राप्तिः इति वदन्ति। वेदान्तदर्शने किं स्थानमस्ति नित्यकर्मणाम्? नहीं यदि ये खलु यैः खलु साकारत्वेन उपासनं क्रियते ते गच्छन्तु, निराकारत्वेन यदि उपासना क्रियते तर्हि नित्यकर्मणां स्थानं। परन्तु नित्यकर्माणि कानि भवन्ति? अकरणे प्रत्यवाय साधना। यदि न क्रियेत करणे लाभो नास्ति, यदि न क्रियेत तर्हि हानिः स्यात्। तर्हि तेन किं प्रयोजनं? तैर्वा किं प्रयोजनं? चित्तशुद्धिः भवति। परिशुद्धे चितसि परिशुद्धे दर्पणे यथा अस्माकं प्रतिबिम्बः साक्षात् आगच्छति तद्वत् तत्रापि कर्मकरणेन एक्स्पीरियन्स् इति शब्देन भाव्यं खलु। एवम् अत्र विद्वद्भिः प्रश्नः उपस्थाप्यते, एते उत्तराणि यच्छन्ति, तस्यापि विवादः फलं न चित्तशुद्धिः। ये श्रोतारः सन्ति ते इमान् विषयान् जानन्ति। इदानीम् अहम् अग्रिमां वक्त्रीम् अध्यापिका रत्नावसु महोदयां प्रार्थयामि ते आगत्य वेदांत परिभाषायाम् अंतःकरणस्वरूपम् अंतःकरणवृत्तिश्च इति विषये स्वभाषणं प्रस्तुवन्तु। गतदिवसे अत्र ईदृशमेकं सत्रमासीत्। तस्मिन् सत्रे आवयोः अर्थात् स्कूल ऑफ वेदिक स्टडीज गोल्पाट इंस्टीट्यूट ऑफ कल्चर शेषय्य अनयोः संयुक्त तत्त्वावधानेन कर्मशाला प्रचलति। द्वादशवादनाभ्यन्तरे मया तत्र गन्तव्यं पुनः। अयं मूर्खः क्षन्तव्यः। इदानीं गम्यते चेत् तदर्थम् आज्ञा प्रार्थना क्रियते। अनुमोद्यताम्।
श्री शारदा रामकृष्णाभ्यां नमो नमः। श्री गुरुभ्यो नमः। नमः सदसे नमः सदसस्पतये। प्रकृतिं परमां अभयां वरदां नवरूपधरां जनतापहरां शरणागत सेवकतोषकरीं प्रणमामि परां जननीं जगतां। मनसा स्वरूप विषये यदुक्तं धर्मराजाध्वरेन्द्रेण तदीये वेदांत परिभाषा ग्रंथे तदवलंब्य अति सरल संस्कृतेन सामान्यतः संक्षेपेण च वेदांत किंचित विवक्ष्यामि। वेदांत खसूचिरहं न प्रवीणानां कृते प्रबुद्धानां वा कृते परं बालानां मंदानां च कृते, अर्थात विद्यार्थिनां कृते, नवीन विद्यार्थिनां कृते। मनो नाम अंतःकरणं परं न इंद्रियम् इति अद्वैत वेदांत सिद्धान्तः। तत्र न्याय वैशेषिक दर्शने मनस इंद्रियत्वं निरवयवत्वं च स्वीकृतम्। तत्र मनो नवमं द्रव्यं अणुपरिमाणं च, परम अद्वैत वेदान्ते मन अंतःकरणं वा न निरवयवं यतः तत् कार्यवस्तु साधित्वात् तत् सावयवं च उक्तं च वेदांत परिभाषायां न तावद् अंतःकरणं निरवयवं साधि द्रव्यत्वेन सावयवत्वात् इति। कार्यं साधि च यदिदं अंतःकरणं मनो वा तस्य साधित्वं श्रुतिषु उपादितं। तथा च बृहदारण्यकोपनिषदि श्रूयते तन्मनो अकुरुत इति। अन्यत्रापि श्रुतिवचनं तन्मनो असृजत इत्यादिकम्। पुनश्च न तावद् अंतःकरणम् इन्द्रियम् इति किमपि प्रमाणवाक्यम् अस्ति। न तावद् अंतःकरणम् इन्द्रियम् इति मानवस्ति इति धर्मराजाध्वरेन्द्र। पूर्वपक्षी श्रीमद्भगवद्गीता वचनं मनःषष्ठानि इन्द्रियाणि इति प्रमाणवचनम् इति यदि वदेत् तत्रोच्यते वेदांत परिभाषाकारेण तत्र अनेन्द्रियेणापि मनसा तत्र केवलं षट्त्व संख्या पूरणं कृतं, न इन्द्रियत्वं मनसः प्रतिपादितम्। इन्द्रियगत संख्या पूरणम् इन्द्रियेणैव कर्तव्यम् इति नियमोऽपि नास्त्येव। यदि तथा स्यात् तर्हि यजमान पंचमा इडां भक्षयन्ति इति प्रयोगोऽपि अयुक्त एव स्यात्। अत्र यजमान इडां भक्षयति चतुर्भिः ऋत्विग्भिः सह, परं स ऋत्विक् न भवति। अनृत्विजा यजमानेन तत्र ऋत्विग्गत पंचत्व संख्या पूरणमात्रं बोधितं। मिलित्वा पंच जना इडां भक्षयन्ति, चत्वारो ऋत्विजा एको यजमानश्चेति। एवमेव वचनमस्ति वेदान् अध्यापयामास महाभारत पंचमान् इति। अत्रोदाहरणे न महाभारतस्य साक्षात् वेदत्वं बोद्धं, किन्तु चत्वारो वेदा महाभारतं च इत्याहत्य पंच पाठनीय ग्रन्था अध्यापिता इत्येव तात्पर्यम्। अत्र अवेदेन महाभारतेन अध्यापनीय विषयाणां पंचत्व संख्या पूरणमेव कृतम् इत्यवधेयम्। पुनश्च तत्र मनसः अनिन्द्रियत्व पक्षे श्रुति प्रमाणं स्मारितं धर्मराजाध्वरेन्द्रेण वेदांत परिभाषायाम्। तत्श्रुतिवचनं नाम इन्द्रियेभ्यः परा ह्यर्था अर्थेभ्यश्च परं मनः, मनसस्तु परा बुद्धिर् इत्यादिकम्। ईदृशस्य सावयवस्य द्रव्यस्य अंतःकरणमित्यस्य परिणाम विशेष अंतःकरण वृत्तिरिति। अंतःकरण वृत्तिं विना अद्वैते साक्षात् ज्ञानं प्रत्यक्षं वा नोदेति। तथा अंतःकरण वृत्त्यवच्छिन्नं चैतन्यं च प्रमाण चैतन्यम् इत्यभिधीयते। केयं वृत्तिः कथं संघटते अयं परिणामः? वेदांत परिभाषायाम् उच्यते यथा तडागोदकं छिद्रान् निर्गत्य कुल्यात्मना केदारान् प्रविश्य तद्वदेव चतुष्कोणाद्याकारं भवति, तथा तैजसमन्तःकरणं चक्षुरादिद्वारा निर्गत्य घटादिविषयदेशं गत्वा घटादिविषयाकारेण परिणमते।
स एव परिणाम वृत्तिरित्युच्यते इति। पुष्करिण्या जलं स्वतः विशेषाकार रहितमपि क्षेत्राणि प्रविश्य क्षम्यतां यथा क्षेत्राणाम् आकारः तादृशाकारमेव गृह्णाति तत् पुष्करिणी जलम् एवं तैजसम् अंतःकरणमपि विषय प्रत्यक्ष काले विषयाकारेण परिणतं भवति विषयदेशं गत्वा। ब्रह्म साक्षात्कारे अपि एवमेव भवति। ब्रह्माकार अंतःकरण वृत्तिर उदेति। आकार शब्देनात्र शारीरिक आकारो न बोध्य परं स्वरूपमिति ग्रहणीयम्। यदि घट प्रत्यक्षे घटाकारान्तःकरण वृत्ति ब्रह्म साक्षात्कारेऽपि ब्रह्माकार अंतःकरण वृत्ति तदा अनित्येन घटेन सह नित्य शुद्ध बुद्ध मुक्त स्वभावस्य ब्रह्मणो को भेद इति पृष्ठे वक्तव्यम्। भेदस्तावत् अस्त्येव। घटाद्याकारान्तःकरणवृत्तेर् अनन्तरं भिन्न विषयाकारा अंतःकरणवृत्तिर् उदेति। स्वविरोधी वृत्त्युत्पत्ति पर्यन्तम् एकस्या वृत्ते अंतःकरणवृत्तिरिति स्थायित्वम् अभ्युपगतम्। परं ब्रह्माकारान्तःकरणवृत्तेर् अनन्तरं कापि अपरा अंतःकरणवृत्तेरुदयो न भवति। पुनः वृत्ति घटादि विषयान् न प्रकाशति। तेषाम् अज्ञानकृतम् आवरणनाशं केवलं करोति। यतः वृत्ति स्वयं जडा एव। जडेन प्रकाशनं न संभवति। विषयस्य प्रकाशनं तत् प्रतिफलितेन चैतन्येन एव घटते। किन्तु ब्रह्म साक्षात्कार काले केवलं वृत्त्या आवरणाभिभव अर्थात आवरण ध्वंस एव भवति। स्वप्रकाशं चैतन्य रूपं ब्रह्म स्वयमेव प्रकाशते। तस्य प्रकाशे चैतन्यान्तरं नापेक्षते। तथोक्तं पंचदशी ग्रंथे विद्यारण्य मुनिना बुद्धे तस्थ चिदाभासो द्वावोपि व्याप्नुतो घटं तत्रा ज्ञानं धिया नश्येत् आभासेन घटस्फुरेत् इति। अपि च अत्रावधेयं ब्रह्मणि वृत्ति व्याप्यता अस्ति न तु फलव्याप्यता। अस्यार्थ फलव्याप्यता नाम चैतन्येन विषयस्य प्रकाश ज्ञानम् इति। वस्तुतः धारावाहिक ज्ञानस्थले न विभिन्न ज्ञानानां धारा प्रवाह इति बोध्यम्। यतः तत्र यत् विषयकं ज्ञानं तदाकारा अंतःकरण वृत्ति एका एव न तु नाना। अतएव न ज्ञानभेद इति। युगपत् बहूनां विषयाणां प्रत्यक्ष ज्ञानं भवति इति न सत्यम्। युगपत् ज्ञानं भवति इति तु आभासते प्रतीयते इत्येवं। युगपत् रसास्वादनं चित्रदर्शनं गीतश्रवणं किञ्चित् स्पर्शनम् इति च भवति इति योऽनुभवः स न एकः परं बहवः अनुभवास्तत्र क्रमेण झटिति च घटन्ते शतपत्र पत्रशत व्यतिभेदनवत्। पुनश्च अपरं मूलं तत्त्वं श्रद्धा अपि च अपरम् अपि अत्रावधेयं किमपि मूलं तत्त्वं काम संकल्पो विचिकित्सा श्रद्धा अश्रद्धा धृतिर् अधृतिर् धीर् ह्री भीर् इत्येतत् सर्वं मन एव इति बृहदारण्यकोपनिषत् वचने धी शब्देन वृत्तिरूप ज्ञानमेव अभिहितम् इति अद्वैतमतम्। वृत्तिरूप ज्ञानस्य मनोधर्मत्वम् अंगीक्रियते। वृत्ति विशिष्टं चैतन्यम् आदिमत्। ज्ञानावच्छेदकत्वात् वृत्तौ ज्ञानत्वस्य उपचारः स्वीक्रियते। तदुक्तं पंचपादिका विवरणे अंतःकरण वृत्तौ ज्ञानत्वोपचारात्। अपरश्च प्रश्नः यदि भवेत् प्रातिभासिक वस्तूनां ग्रहणे
अर्थात ब्रह्मज्ञानस्थले किं भवति? प्रातिभाषिक वस्तूनाम् अंतःकरणवृत्तिः न भवति। कथं वा भवेत्? वस्तुगत्या रज्जौ सर्पभ्रमस्थले सर्पस्तु तत्र नास्ति एव। अंतःकरणं कथं विषयदेशं गच्छेत्? एवमेव सर्पे पुष्पमाला भ्रमे, सुक्तिकाखण्डे च रजत भ्रमे, माला रजताद्याकार अंतःकरणवृत्तिर्नोदेति। कथं तेषां ज्ञानं भवति इति चेत् सर्वं तत् साक्षिभाष्यम् एव इति अद्वैत तत्त्वम्। इति तु प्रसंगान्तरम् अन्यत्रालोचनीयम्। इदमत्रावधेयं केवलं विषयाकार अंतःकरणवृत्तिर्भवति। ज्ञेय विषयाकार प्रत्यक्षेण ज्ञेय विषयाकार अंतःकरणवृत्तिर्भवति, किन्तु ज्ञानाकार अज्ञानाकार वा अंतःकरणवृत्तिर्नैव भवति। तथा सति अनवस्था एव भवेत्। इत्यनुमति विस्तरेण आयोजकेभ्यः सर्वेभ्यो भूयसी कृतवेदितां विनिवेद्य विरमामि। नमः सर्वेभ्यः। अस्मिन् सत्रे प्रथमवक्तुः पूर्वमेव स्थानत्यागकारणतः प्रश्नाः पूर्वमेव उपस्थापिताः। इतः परं सत्रस्य सर्वेषां वक्तॄणां विषयोपस्थापनात् परं सत्रान्ते एव प्रश्नाः भविष्यन्ति। अस्य सत्रस्य इदमेव अन्तिमं भाषणमासीत्। अतः सम्प्रति पुनः विद्वांसः अनुरुध्यन्ते प्रश्नान् उपस्थापयन्तु इति।